हस्तिदर्दं ष्टष्टिदर्भुजः हिष्णर्भोजनं भोक्ता सहिष्णर्जगदानुजः विजयो देता विश्वयोनिः पुनर्वसुः संग्रह स्वर्गो धृतात्मा यमो यमः अतीन्द्रियो महामायो महोत्साहो महाबलः श्रीमानमेयात्मा महाधृतसुरानन्दो गोविन्दो गोविदाम्पतिः पद्मनाभ प्रजापतिः धर्मर्शन शास्ता विश्रुतात्मा सुरारिः सत्य सत्य पराक्रमः ईशोणिमिषस्रग्रीवाचस्पतिर्धारधीः निर्ग्रामणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् निवृत्तात्मा सम्प्रदः सम्प्रवर्धनः संवर्तको वह्निरनिलो धरणीधरः प्रसन्नात्मा विश्वसुर विश्वभक्तिवः सत्कृतः साधुर्जन्मन्नारायणो नरः प्रमेयात्मा विशिष्टशिष्टगच्छुतिः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः महेन्द्र वसुतो वसुः नैकरूपो बृहद्रूपस्य विविष्टः प्रकाशनः तेजोदिधरः प्रकाशात्मा प्रदापनः स्पष्टाक्षरो मन्त्रश्चन्द्रां सर्भास्करद्युतिः शोद्भवो भानशिषबिन्दुः सुरेश्वरः औषधञ्जगतस्सेतुः सत्यधर्मपराक्रमः भवन्नादः पवनः पावनानलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः दृग्गिगावर्तनैगमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनञ्जदित् विशिष्टशिष्टेष्टस्य खण्डेन वशो वृषः क्रोधकृत्कर्ता विश्वबाहर्महीधरः प्रविदः प्राणः प्राणदो वासवानुजः पाणिधरधिष्ठानम् अप्रमर्तः प्रतिष्ठितः स्कन्दधर भूया वरदा वायु वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः सूरस्वर्जनेश्वरः गोलस्य पद्मनिभेक्षणः पद्मनाभरविन्दाक्षः पद्मगर्भः शरीरभृतः वृद्धात्मा महाक्षो गरुडध्वजः स्वरभीमः समयज्ञाः विर्हरेः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः रोहितो मार्गो हेतुर्दामोदरः महीधरो महाभागो वेगवानमिताशनः वक्षोवरादेव श्रीगर्भः परमेश्वरः कारणं कर्ता विकर्ता गहनो ग्रहः संस्थानस्थानदोद्रुवः परमस्पष्टतुष्टपुष्टशुभेक्षणः विरामो मार्गो नयोनयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रदोः गर्भः शत्रुघ्ना व्याप्तो वायुरथोक्षजः वर्षणः कालः परमेष्टि परिग्रहः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः वरस्थानः प्रमाणं बीजमं व्ययम् अर्थो महाकोशो महाभोगो महाधनः विन्नस्तविष्टो भूधर्मयोगो महामघः नक्षत्रणीमिरनक्षत्री क्षमः क्षामः समीहणः यद्यो महेद्यश्च कृतस्तत्रं सुदाङ्गतिः सर्वगर्हीनिवृत्तज्ञानमुत्तमं मृदस्सूक्ष्माशुभाषस्वरस्रहर्गो मनोहरोदितक्रोधो वीरबाहुर्विदारणः नैगात्मानैककर्मकृतः वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मे सदक्षरवसक्षरम् अभिज्ञाता सहस्रांशर्विधाता कृतलक्षणः सिंहाभूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः मृगवस्सोमः पुरुजित् पुरुसप्तमः नयोदयः सत्यसन्धोदाशारः शाश्वताम्पतिः साक्षी मुकुन्दा विक्रमः भोडिधरणन्तात्मा महोदितिशयोऽन्तकः स्वाभाव्योजितामित्रः प्रमोदनः आनन्दो नन्दः सत्यधर्मा त्रिविक्रमः कविलाचार्यः कृतज्ञा मेदिनेपतिः महाशृङ्गः कृता
कान्तकृतो महावराहो गोविन्द सुशेलः कनकाङ्गदी उद्योगभीरोगहनो गुप्तश्च करगदाधरः स्वाङ्गोदितः कृष्णाभिडः सङ्घर्षणाच्छिदः करुणो वारुणो वृक्षः पुष्कराक्षो महामणाः वनमालेहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसक्तमः खण्डपरसुरदारुणा द्रविणप्रदः सर्वदृग्व्याघो भाजस्पतिरयोनिजः सामगत्सामानिर्वाणम् भेषजम् विषगुच्छमशान्तो निष्ठा शान्तिः परायणः स्रष्टा गमनः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः निवर्तात्मा संक्षेप्ता क्षेमगुच्छिवः श्रीवत्सपक्षा श्रीवाघः श्रीपति श्रीमताम्बरः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः अश्वङ्ग शिवानन्दोऽनन्दर्ज्योतिर्गणेश्वरः आत्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः सर्वलक्ष्यशाश्वतस्थिरः भूषयो भूषणो भूतर्विशोकः शोकनाशनः पुष्पारक्षितः कुम्भाविशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो विदविक्रमः सूरसूरगणेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामबालः कामेकान्तः कृतागमः विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मा ब्रह्म विवर्धनः ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मा महादेव महारगः महाकृतर्महायज्वा महायज्ञो महाहविः स्तव प्रियस्तोत्रम् सुधिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयो तीर्थकरावसुरेतावसप्रदः प्रदो वासुदेवो सर्वस्मणा हविः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सुरसेनो श्रेष्ठः सन्निवासः सुयामुणः वासो वासुदेवः सर्वासुनिवयो नलः दर्पदो दर्तो दर्धरो दापराजितः मूर्तिर्दीप्तमूर्तिरमूर्तिमान् मूर्तिरव्यक्तशितमूर्तिशिदाननः पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः वर्णवर्णो हेमाङ्गोराङ्गश्चन्दनाङ्गधीरः विषमशून्यो भृताशीरजलश्चलः मानदो मान्यो लोकस्वामी मेधा मेधुजो धन्यः सत्यमेधाधराधरः सर्वशस्त्रप्रदाम्बरः ग्रहो निग्रहो व्यग्रोऽनेकः शृङ्गो गदाकृजः चतुर्बाहो चतुर्व्यूहश्चतुर्गतिः आत्मा चतुर्भावश्चतुर्वेदविवेकपादावर्तानिवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः सुगन्धस्तन्दवर्धनः कर्मा महाकर्मा कृतकर्मा कृतागमः सुन्दरः सुन्दरतराः सुलोचनः वाजनः शृङ्गीर्यन्तः सर्वविद्यैः सर्वभागेश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुन्दरः कुन्दः पर्जन्यः पावनानिलः मृदांशो मृतपपुः सर्वज्ञः सर्वतोमुखः शत्रुदापनः योजोदुम्बरोऽश्वत्थश्चाणूरान्द्रनिषूदनः सहस्रार्चिः सप्तयुह्वा सप्तयुधा सप्तवाहनः रणघोचिञ्चो भयकृद्भयनाशनः गृहस्थो गुणभुर्निर्गुणो महाधृतस्वधृतस्वास्थ्य प्राग्वंशो वंशवर्धनः योगी योगीश सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्वेद दण्डागमयिदागमः पराजितः सर्वसहो नियन्ता नियमो यमः सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियारोह प्रियकृत्प्रीतिवर्धनः विहाय सगदरजोदरसुरजरसुभमग्निवः रविर्विरोधनः सूर्यः सविता रविलोचनः बहुभुद्भोक्ता सुभदानैकदाग्रजः निर्विन्नः सदा बर्हि लोकाधिष्ठानमद्भुतः सनातनः कपिलः कविरव्ययः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः पुरः कुण्डले चक्रे विक्रम्योर्दशासनः शब्दादिकः शब्दशः शिशिरः शर्वरीकरः दक्षा दक्षिणः क्षमिनाम्बरः विश्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः विष्कृतिः पुण्यादिस्वप्ननाशनः वीरः रक्षण
जनः सन्तो जीवनं पर्यवस्थितः सुतरश्लोकभीरात्मा विदिशो व्यादिशो दिशः जननो जन जन्मादर्भीमो भीम पराक्रमः भगः सप्तधाचार प्राणदः पणवप्पणः प्राणजीवनः तत्त्वविधेकात्मा जन्म मृत्युजरादिगः यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नाद एव नन्दन सृष्टा शिदीश पापनाशनः पाणिरक्षोभ्यः सर्वप्रहरणायुधः पाणिरक्षोभ्यः सर्वप्रहरणायुधः वनमाली गदी शार्ङ्गी शङ्खी चक्री धनन्दगी नारायण विष्णुर्वासुदेवोऽभिरक्षत वनमाली गदी शार्ङ्गी शङ्खी चक्री धनन्दगी नारायण विष्णुर्वासुदेवोऽभिरक्षत कीर्तनीयस्य केशवस्य महात्मनः सहस्रं दिव्यानामशेषेण प्रकीर्तितम् इदं शृणुयान् नित्यं यष्टाभिपरिकीर्तयेत् वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् प्राप्नुयात् धर्ममर्थार्थी प्राप्नुयात् कामे प्रजार्थे जाप्तया प्रजा नान्यस्तदोत्थाय श्रुतिस्तद्गतमानसः वासुदेवस्य नाम्ना वेद प्रकीर्तयेत् प्राप्नोति विपुलं याति प्राधान्यमेव च प्राप्नोत्यर्थमयं वदिताप्नोति वीर्यं तेजश्च विन्दति रोगार्थो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् मुच्येदापन्नापदः पुरुषः पुरुषोत्तमं नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रियो मर्त्यो वासुदेव पराजनः शुद्धात्मा यादि ब्रह्म सनातनं वासुदेव भक्तानां शुभं विद्यते क्वचित् मृत्युजराव्याधेभयं नैवोपजायते समधीयान श्रद्धा भक्ति समन्वितः आत्मसुरक्षां देश्रेधते स्मृतिकीर्तिभिः क्रोधोर्जमात्सर्यं न लोभो नाशुभामतिः पुण्यानां भक्तानां पुरुषोत्तमे चन्द्रार्कनक्षत्रं संदिशो भूर्महोदधिः देवस्य वीर्येण विधृतानि महात्मनः सुरासुरगन्धर्वं स यक्षोरगराक्षसवर्तवेदं कृष्णस्य भगराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं हृदिः वासुदेवात्मकाम्याः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमं परिकल्पितः प्रभवो धर्मो सर्वस्य प्रपुरच्छुतः पितरो देवा महाभूतानि धातवः जङ्गमं देवं जगन्नारायणोद्भवं योगो ज्ञानं दधा साङ्ख्यं विद्याधल्पादिकर्मजास्त्राणि विज्ञानं नेतत् सर्वं जनार्दन एको विष्णुर्महद्भूतं बृहद्भूतान्यनेकशः व्याप्यभूतात्मा भुञ्जे विश्वभवव्ययः तपं भगवतो विष्णोर्व्याधेन कीर्तितं पठेदिच्छे पुरुषश्रेयः प्राप्तं सुधानि च श्रेयस्वरमजं देवं जगतः प्रभमव्ययं भजं ते पुष्कराक्षं न देयान्ति पराभव ॐ नम इति पद्मपत्रविशालाक्षा पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां भ्राता भवजनार्दना श्रीभगवानुवाच नाम सहस्रेण स्तोतुमिच्छति पाण्डवा योऽहमेकेन श्लोकेन सुतये मनसंशयः ॐ नम इति उवाच वासुदेवस्य वासुदं ते जगत्त्रयं भूतनिवासोऽसि वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तु ॐ नम इति पार्वत्युवाच येन रघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितेर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम नाम वरानन ॐ नम इति ब्रह्मोवाच नमोऽस्मनन्ताय सहस्रमूर्तये सहस्रपादाक्षिभिरोर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते
नमस्ते सहस्रकोटिगधारिणे नमः सहस्रकोटिगधारिण भूं नम इति संजय उवाच यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः श्रीविजयो भोदरद्रुवाणे धर्मधर्मः श्रीभगवानुवाच चिन्तयन्तो मां ये जनाः पर्युभाषते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृताः धर्मसंस्थापनार्थाय सम्भवामि युगे युगे विषन्नासिभिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सर्वेभ्य नारायण शब्दमात्रं विमुक्तदुःखासीनो भवन्ति आर्ता विषन्नासिभिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकेत्य नारायण शब्दमात्रं विमुक्तदुःखासीनो भवन्ति यदक्षरपदभ्रष्टं मात्राहीनं तीर्थमेत तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तुते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायैव समर्पयामि श्रीमन्नारायणायैव समर्पयामि सर्वं श्रीकृष्णार्पणमस्तु ओम अस्मद्गुरुभ्यो नमः जय श्रीमन्नारायण ओम वेंकटेश भगवान की ओम लक्ष्मी मैया की जय श्रीमन्नारायण now we start the Nama Sankirtana 7:32 8 o'clock we will have the Nama Sankirtana and then followed by Archana and Mahaprasadam.
నారాయణం కమలనయనం నారాయణం పూజితిలకం నారాయణం పూజితిలకం నారాయణం కింద పెట్టింది కాదు రామ్ రామ నారాయణ